भावङ्गतैव मयाय स्वयं कर्मबन्धो घोरं दुःखं भवगतो दुर्निवार करोति। तस्याप्यस्य त्वयि जिनरवे भक्तिरुन्मुक्तये चेत् जेतुं शक्यो भवति न तया कोपरस्तापहेतु। ज्योतिरूपं दुरितनिवहद्वान्तविध्वंसहेतुं त्वामेवाहुर्जिनवर चिरं तत्त्वविद्याभियुक्ता। चेतोवासे भवसि च मम स्फारमुद्भासमान। तस्मिन्नंह कथमिव तमो वस्तुतो वस्तुमीष्टे। आनन्दाश्रुस्नपितवदनं गद्गदं चाभिजल्पन् यश्चायेतत् त्वयि दृढमनः स्तोत्रमन्त्रैर्भवन्तं तस्याभ्यस्तादपि च सुचिरं देहवल्मीकमध्यान् निष्कास्यन्ते विविधविषमव्याधय काद्रवेया। प्रागेवेह त्रिदिवभवनादेश्यता भव्यपुण्यात् पृथ्वीचक्रं कनकमयतां देवनिम्ने त्वयेदं ध्यानद्वारं मम रुचिकरं स्वान्तगेहं प्रविष्ट। तत्किं चित्रं जिन वपुरिदं यत् सुवर्णीकरोषि। लोकस्यैकस्त्वमसि भगवन्निर्निमित्तेन बन्धु। त्वय्येवासौ सकलविषयाशक्तिरप्रत्यनीका। भक्तिस्फीतां चिरमधिवसन्मामिकाञ्चित्तशय्यां मय्युत्पन्नं कथमिव तत् क्लेशयुधं सहेथा। जन्माटव्यां कथमपि मया देव दीर्घं भ्रमित्वा प्राप्तैवेयं तव नयकथा स्फारपीयूषवापि। तस्यां मध्ये हिमकरहिमव्यूहशीते नितान्तं निर्मग्नं मा न जहति कथं दुःखदावोपतापा। पादन्यासादपि च पुनतो यात्रयाते त्रिलोकी। हिमाभासो भवति सुरभि श्रीनिवासश्च पद्म। सर्वाङ्गेन स्पृशति भगवंस्त्वय्यशेषं मनो मे। श्रिय किं तत्स्वयमहर हरयन्न मामभ्युपैति। पश्यन्तं त्वद्वचनममृतं भक्तिपात्र्या पिबन्तं। कर्मारण्यात् पुरुषमसमानन्दधाम प्रविष्टं। त्वां दुर्वारस्मरमद हरन् त्वत्प्रसादैकभूमिं। क्रूराकारा कथमिव रुजा कण्टकानिर्लुठन्ति। पाशा
परस्तादृशो रत्नवर्ग दृष्टिप्राप्तो हरति स कथं ज्ञानरोगं नराणां प्रत्यासक्तिर्यदि न भवतस्तस्य तच्छक्तिहेतु हृद्य प्राप्तो मरुदपि भवन्मूर्तिशैलोपवाहि सद्य पुंसां निरवधि रुजाधूलिबन्धं धुनोति ध्यानाहूतो हृदयकमलं यस्य तु त्वं प्रविष्ट तस्याशक्त्य कविः भुवने देव लोकोपकार जानासि त्वं मम भवे भवेयच्च यादच्च दुःखं जातं यस्य स्मरणमपि मे शस्त्रवन्निष्पिनष्टि त्वं सर्वेश सकृप इति च त्वामुपेतोऽस्मि भक्त्या यत्कर्तव्यं तदिह विषयं देव एव प्रमाणम् प्रापद्दैवन्तवन्ति पदैर्जीवकेनोपदिष्टैः पापाचारी मरणसमये सारमेयोऽपि सौख्यम् सन्देहो यदुपलभते वासवश्री प्रभुत्वं जल्पञ्जाप्यैर्मणिभिरमलैस्त्वन्नमस्कारचक्रं शुद्धे ज्ञाने शुचिनि चरिते सत्यपि त्वय्यनीचा भक्तिरनो चेदनवधि सुखावञ्चिका कुञ्चिकेयं शक्योद्घाटं भवति कथं मुक्तिकामस्य पुंसो मुक्तिद्वारं परिदृढमहामोह मुद्रा कवाटम् प्रच्छन्न खल्वयमघमयैरन्धकारैः समन्तात् पन्थामुक्ते स्थपुटितपदक्लेशगर्तैरगाधैः तस्करुस्तेन व्रजति सुखतो देव तत्त्वावभासि यद्यग्रेग्रे न भवति भवद्भारतीरत्नदीप आत्मज्योतिर्निधि रनवधि द्रष्टुरानन्दहेतु कर्मक्षोणीपटल पिहितो यो न वाप्य परेषां हस्ते कुवर्न्त्यनति चिरतस्तं भव्यभक्तिभाज स्तोत्रैर्बन्ध प्रकृति परुषोद्दां धात्री खनित्रैः प्रत्युत्पन्नानय हिमगिरेरायता चामृताभे या देव त्वत्पदकमलयो संगता भक्तिगंगा चेतस्तस्यां मम रुचि वशादाप्लुतं क्षालितां कल्माषं यद्भवति किमियं देव सन्देहभूमि प्रादुर्भूतस्थिरपद सुखत्वामनुध्यायतो मे त्वय्येवाहं सैति मतिरुत्पद्यते निर्विकल्पा नित्यैव
दोषरूपान् दोषात्मानोऽप्यभिमत फलास्त्वत् प्रसादाद् भवन्ति मिथ्यावादं मलमपनुदन् सप्तभङ्गीतरङ्गै वागम्भोधि भुवनमखिलं देव परेति यस्ते तस्यावृत्तिं सपदि विबुधाश्चेतसैवाचलेन व्यातन्वन्त सुचिरममृता सेवया तृप्नुवन्ति आहार्येभ्यः स्पृहयति परं यः स्वभावादहृत्य शस्त्रग्राही भवति सन्ततं वैरिणायश्च शक्य सर्वाङ्गेषु त्वमसि सुभगस्त्वं न शक्य परेषाम् तत्किं भूषा वसन कुसुमै किं च शस्त्रैरुदस्त्रै इन्द्रसेवां तव सुकुरुतां किं तया श्लाघनं ते तस्यैवेयं भवलय करिश्लाघ्यतामातनोति त्वं निस्तारी जनन जलधे सिद्धिकान्तापतिस्त्वं त्वं लोकानां प्रभुरिति तव श्लाघ्यते स्तोत्रमित्थम् वृत्तिर्वाचामपरसदृशी न त्वमन्येन तुल्य स्तुत्युद्गारा कथमिव ततस्त्वय्यमीन क्रमन्ते मैवं भुवंस्तदपि भगवन् भक्तिपीयूषपुष्टा ते भव्यानामभिमतफला पारिजाता भवन्ति कोपावेशो न तव क्वापि देव प्रसादो व्याप्तं चेतस्तव हि परमोपेक्षयैवानपेक्षम् आज्ञावश्यं तदपि भुवनं सन्निधिर्वैरहारी क्वैवं भूतं भुवनतिलक प्राभवं त्वत्परेषु देवस्तोतुं त्रिदिवगणिका मण्डलिगीतकीर्तिं तोतूर्ति त्वां सकलविषय ज्ञानमूर्तिं जनोय तस्य क्षेमं न पदमटतो जातु जोहूर्तिपन्था तत्त्वग्रन्थस्मरणविषयेनैष मूर्तिमत्र्य चित्ते कुर्वन्निरवधि सुखज्ञानदृग्वीर्यरूप देव त्वां समयनियमादादरेण स्तवीति श्रेयो मार्गं स खलु सुकृती तावता पूरयित्वा कल्याणाना भवति विषय पञ्चधा पञ्चितानाम् भक्तिप्रभवमहेन्द्रपूजितपद त्वत्कीर्तनेन क्षमा सूक्ष्मज्ञानदृशोऽपि संयमभृत् केहन्तमन्दा वयम् अस्माभिस्तवनच्छलेन तु परस्त्वयादरस्तन्यते स्वात्माधीनसुखैषिणां सख
वादिराजमनुतार्किकसिंह वादिराजमनुकाव्यकृतस्ते वादिराजमनु भव्यसहाय।